सदा विमुक्तिसाधकं कलादरावलौसकं विलासिलोकरक्षकम् अनायकैकनायकं विलासितेकदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् नतेतरातिभीकरं नमोदितार्कभास्वरं नमत्सुरारिनिर्जरं नतादिकापदुत्तरं सुरेश्वरं निधीश्वरं कलेश्वरं तमाश्रये नतादिकापदुत्तरं नमस्तलोकशङ्करं दरेतरोदरं वरं वरे भवक्रमुक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्करम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वजन्मनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं दजे पुराणवारणं नितान्तकान्तदन्तकान्तमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृत्तनं सुदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सद्गतं महागणेश पञ्चरत्नमादरे वयोन्वहं सजल्पचित्रवासुकेरुविस्मरं गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्